साधिभूताधिदैवम् मा साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मा ते विदुर्युक्तचेतसः इति श्रीभगवद्गीतायाम् श्रीकृष्णार्जुनसंवादे ज्ञान विज्ञान योगो नाम सप्तमो अध्यायः साधिभूत अधिदैवम् मां साधि च ए विदुहु प्रयाण काले अपि च मां ते विदुः युक्त चेतसः साधिभूताधिदैवम् मां माम् साधियज्ञम् च ये विदुः साधियज्ञम् च ये विदुः प्रयाणकालेऽपि च माम् युक्तचेतसः ते वि दुर्युक्तचेतसः साधिघोताधिरैवं माम् च ए विदुः साधिभूताधिदैवं माम् साधियज्ञम् च ए विदुः प्रयाणकालेऽपि च माम् ते प्रयाणकालेऽपि च मान्ते विदुर्युक्तचेतसः साधिभूताधिदैवं मां साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मान्ते विधर्युक्तचेतसः साधिभूताधिदैवं मां साधियज्ञं च ये विदुः चेतसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया ब्रह्मविद्याया योगशास्त्रे योगशास्त्र श्रीकृष्णार्जुन संवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः ज्ञानविज्ञान